अथ 26 सर्गः। प्रसक्ताश्रुमुखी त्वेवम् ब्रुवती जनकात्मजा, अधोगतमुखी बाला विलप्तुमुपचक्रमे। उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति, उपावृत्ता किशोरीव विचेष्टन्ती महीतले। राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा, रावणेन प्रमथ्याहमानीता क्रोशती बलात्। राक्षसी वशमापन्ना भर्त्स्यमाना च दारुणम्, चिन्तयन्ती सुदुःखार्ता नाहम् जीवितुमुत्सहे। न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः, वसन्त्या राक्षसी मध्ये विना रामम् महारथम्। अश्मसारमिदम् नूनमथवाप्यजरामरम्, हृदयम् मम येनेदम् न दुःखेन विशीर्यते। धिङ्मामनार्यामसतीम् याहम् तेन विना कृता, मुहूर्तमपि जीवामि जीवितम् पापजीविका। चरणेनापि सव्येन न स्पृशेयम् निशाचरम्, रावणम् किम् पुनरहम् कामयेयम् विगर्हितम्। प्रत्याख्यानम् न जानाति नात्मानम् नात्मनः कुलम्, यो नृशंसः स्वभावेन माम् प्रार्थयितुमिच्छति। छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वाग्नौ प्रदीपिता, रावणम् नोपतिष्ठेयम् किम् प्रलापेन वश्चिरम्। ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः, सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंक्षयात्। राक्षसानाम् जनस्थाने सहस्राणि 14, एकेनैव निरस्तानि समाम् किम् नाभिपद्यते। निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा, समर्थः खलु मे भर्ता रावणम् हन्तुमाहवे। विराधो दण्डकारण्ये येन राक्षसपुङ्गवः, रणे रामेण निहतः समाम् किम् नाभिपद्यते। कामम् मध्ये समुद्रस्य लङ्केयम् दुष्प्रदर्शना, न तु राघवबाणानाम् गतिरोधो भविष्यति। किम् नु तत्कारणम् येन रामो दृढपराक्रमः, रक्षसापहृताम् भार्यामिष्टाम् यो नाभिपद्यते। इह स्थाम् माम् न जानीते शङ्के लक्ष्मणपूर्वजः, जानन्नपि स तेजस्वी धर्षणाम् मर्शयिष्यति। हृतेति माम् योऽधिगत्य राघवाय निवेदयेत्, गृध्रराजोऽपि सरणे रावणेन निपातितः। कृतम् कर्म महत्तेन माम् तथाभ्यवपद्यत, तिष्ठता रावणवधे वृद्धेनापि जटायुषा। यदि मामिह जानीयाद्वर्तमानाम् हि राघवः, अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम्। निर्दहेच्च पुरीम् लङ्काम् निर्दहेच्च महोदधिम्, रावणस्य च नीचस्य कीर्तिम् नाम च नाशयेत्। ततो निहतनाथानाम् राक्षसीनाम् गृहे गृहे, यथाहमेवम् रुदति तथा भूयो न संशयः। अन्विष्य रक्षसाम् लङ्काम् कुर्याद्रामः स लक्ष्मणः, महिताभ्याम् रिपुर्दृष्टो मुहूर्तमपि जीवति। चिता धूमाकुलपथा गृध्रमण्डलमण्डिता, अचिरेणैव कालेन श्मशानसदृशी भवेत्। अचिरेणैव कालेन प्राप्स्याम्येनम् मनोरथम्, दुष्प्रस्थानोऽयमाभाति सर्वेषाम् वो विपर्ययः। यादृशानि तु दृश्यन्ते लङ्कायामशुभानि तु, अचिरेणैव कालेन भविष्यति हतप्रभा। नूनम् लङ्का हते पापे रावणे राक्षसाधिपे, शोषमेष्यति दुर्धर्षा प्रमदा विधवा यथा। पुण्योत्सवसमृद्धा च नष्टभर्त्री स राक्षसा, भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना। नूनम् राक्षसकन्यानाम् रुदतीनाम् गृहे गृहे, श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिम्। सान्धकाराहतद्योता हत राक्षसपुङ्गवा, भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः।
यदि नाम स शूरो माम् रामो रक्तान्तलोचनः जानीयाद्वर्तमानाम् याम् राक्षसस्य निवेशमे अनेन तु नृशंसेन रावणेनाधमेन मे समयो यस्तु निर्दिष्टस्तस्य कालोऽयमागतः स च मे विहितो मृत्युरस्मिन् दुष्टेन वर्तते अकार्यम् येन जानन्ति नैरृताः पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतम् नैते धर्मम् विजानन्ति राक्षसाः पिशिताशनाः ध्रुवम् माम् प्रातराशार्थम् राक्षसः कल्पयिष्यति साहम् कथम् करिष्यामि तम् विना प्रियदर्शनम् रामम् रक्तान्तनयनमपश्यन्ती सुदुःखिता क्षिप्रम् वैवस्वतम् देवम् पश्येयम् पतिना विना नाजानाज्जीवतीम् रामः समाम् भरतपूर्वजः जानन्तौ तु न कुर्याताम् नोर्व्याम् हि परिमार्गणम् नूनम् ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहम् महीतले धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये वीरम् रामम् राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेर्भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदम् नास्य दृश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किम् वा मय्यगुणाः केचित् किम् वा भाग्यक्षयो हि मे या हि सीतावरार्हेण हीना रामेण भामिनी श्रेयो मे जीवितान्मर्तुम् विहीनाया महात्मना रामादक्लिष्टचारित्राच्छूराच्छत्रुनिबर्हणात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशनौ भ्रातरौ हि नरश्रेष्ठौ चरन्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवम् विधे काले मर्तुमिच्छामि सर्वतः न च मे विहितो मृत्युरस्मिन् दुःखेति वर्तति धन्याः खलु महात्मानो मुनयः सत्यसम्मताः जितात्मानो महाभागा येषाम् नस्तः प्रिया प्रिये प्रियान्न सम्भवेत् दुःखमप्रियादधिकम् भवेत् ताभ्याम् हि ते वियुज्यन्ते नमस्तेषाम् महात्मनाम् साहम् त्यक्ता प्रियेणैव रामेण विदितात्मना प्राणांस्त्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 26 सर्गः।